रथन्तरे चामे यज्ञेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविघ्वंशतिश्च म एकविघ्वंशतिश्च मे त्रयोविघ्वंशतिश्च मे त्रयोविघ्वंशतिश्च मे पञ्चविघ्वंशतिश्च मे पञ्चविघ्वंशतिश्च मे सप्तविघ्वंशतिश्च मे सप्तविघ्वंशतिश्च मे नवविघ्वंशतिश्च मे नवविघ्वंशतिश्च म एकत्रिघ्वंशच्च म एकत्रिघ्वंशच्च मे त्रयस्त्रिघ्वंशच्च मे यज्ञेन कल्पन्ताम् चतुर्दशश्च मेष्टौ च मेष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विघ्वंशतिश्च मे विघ्वंशतिश्च मे चतुर्वि